श्री स्वामी समर्थ दोस्तों, मैं आज एक विलक्षण बात आपको बताने वाली हूँ। श्री राधिकोवाच। श्री राधे ने ये गणेश स्तोत्र का निर्माण किया है। इस स्तोत्र का पाठ 21 बार करने से सर्व विघ्नों का, संकटों का नाश होता है। श्री राधिकोवाच। परम धाम परम ब्रह्म परेशं परमेश्वरं विघ्ननिघ्नकरं शांतं पुष्टं कांतक मन्नकं सुरासुरेन्द्रये सिद्धेन्द्रे स्तुतं स्तौमि परात्परं सूरपद्मदिनेशं च गणेशं मंगलानयम्। इदं स्तोत्र महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। इति श्री ब्रह्मवैवर्ते श्री राधाकृत श्री गणेश स्तोत्रं संपूर्णम्।